भैरवी मूलमन्त्र। ॐ ह्रीं भैरवी कलौं ह्रीं स्वाहा। त्र्यक्षरी भैरवी मन्त्र। स्त्रैहस्करी हस्तम्। अष्टाक्षरी त्रिपुरभैरवी मन्त्र। हसैहस्करी हसै। श्मशान भैरवी मन्त्र। श्मशान भैरवी नररुधिरास्ति। वसा भक्षिणि सिद्धिं मे देहि। मम मनोरथान् पूरयहु फट् स्वाहा। भैरवी गायत्री मन्त्र। ॐ त्रिपुरायै विद्महे महाभैरव्यै धीमहि तन्नो देवी प्रचोदयात्। भैरवी वन्दना शिवादुती स्वरूपेण हत दैत्यमहाबले। घोरारूपे महारावे भैरवी नमोऽस्तुते। लक्ष्मीलज्जे महाविद्ये श्रद्धे पुष्टिस्वधे ध्रुवे। महारात्रि महाविद्ये भैरवी नमोऽस्तुते। मेघे विद्यावरे भूति बभ्रवी महाकाली। नियति तवं प्रसीदेशे भैरवी नमोऽस्तुते। सर्वस्वरूपे सर्वशक्तिसमन्विते भयेभ्यस्त्राहिनो भैरवी नमोऽस्तुते। एतते मुखं सौम्यं नयनात्र्याभूषितं पातु नाह भीतिभ्यः भैरवी नमोऽस्तुते। मा भैरवी वन्दना सम्पूर्णम्। लिङ्गभैरवी ध्यानमन्त्र। ॐ लिङ्गभैरवी देव्यै नमः। जय भैरवी जय भैरवी। सर्वजगत्स्वरूपिण्यै सर्वभूतेश्वरी नमः। सर्वसङ्कटनिवारिण्यै सर्वसम्पदप्रदायिनि सर्वभूतेश्वरी देव्यै लिङ्गभैरवी नमोऽस्तुते। मा लिङ्गभैरवी स्तुतिः। या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता। नमस्तस्यै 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 नमो। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। शरणागत दीनार्थ परित्राणपरायणे सर्वस्यार्तिहरे देवी नारायणी नमोऽस्तुते। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तुते। शरणागत दीनार्थ परित्राणपरायणे सर्वस्यार्तिहरे देवी नारायणी नमोऽस्तुते। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तुते। मा लिङ्गभैरवी स्तुतिः सम्पूर्णम्। स्तुत्यानया त्वां त्रिपुरे स्तोष्ये भीष्टफलाप्तये।
या व्रजन्ति तां लक्ष्मीं मनुजा सुरपूजिताम् ब्रह्मादयः स्तुतिशतैरपि सूक्ष्मरूपां जानन्ति नैव जगदादिमनादिमूर्तिम् तस्माद्वयं कुचनतां नवकुङ्कुमाभां स्थूलां स्तुमः सकलवाङ्मयमातृभूताम् सद्यः समुद्यतसहस्रदिवाकराभां विद्याक्षसूत्रवरदाभयचिह्नहस्ताम् नेत्रोत्पलैस्त्रिभिरलं कृतवक्त्रपद्मां त्वां हारभाररुचिरां त्रिपुरे भजामः सिन्दूरपूररुचिरं कुचभारनम्रं जन्मान्तरेषु कृतपुण्यफलैकगम्यम् अन्योन्यभेदकलहाकुलमानसास्ते जानन्ति किं जडधियस्तव रूपमम्ब स्थूलां वदन्ति मुनयः श्रुतयो गृह्णन्ति सूक्ष्मां वदन्ति वचसामधिवासमन्ये त्वां मूलमाहुरपरे जगतां भवानी मन्यामहे वयमपार कृपाम्बुराशिम् चन्द्रावतंसकलितां शरदिन्दुशुभ्रां पञ्चाशदक्षरमयीं हृदि भावयन्ति त्वां पुस्तकं जपवटीं मृताढ्यकुम्भं व्याख्याञ्च हस्तकमलैर्दधतीं त्रिनेत्राम् शम्भुस्त्वमद्रितनया कलितार्धभागो विष्णुस्त्वमन्यकमलापरिबद्धदेहः पद्मोद्भवस्त्वमसि वागधिवासभूमि येषां क्रियाश्च जगति त्रिपुरे त्वमेव आकुञ्चवायुमवजित्य च वैरिषट्कामालोक्य निश्चलधियो निजनासिकाग्रम् ध्यायन्ति मूर्धनि कलितेन्दुकलावतंसं तद्रूपमम्लकृतितस्तरुणार्कमित्रम् त्वं प्राप्य मन्मथरिपोर्वपुरर्धभागं सृष्टीकरोषि जगतामिति वेदवादः सत्यं तदद्रितनये जगदेकमातरन्नो चेदशेष जगतः स्थितिरेव न स्यात् पूजां विधाय कुसुमैः सुरपादपानां पीठे तवाम्ब कनकाचलगह्वरेषु गायन्ति सिद्धवनिता सह किन्नरीभिरास्वादितामृतरसारुणपद्मनेत्राः विद्युद्विलासवपुषं श्रियमुद्वहन्तीं यान्तीं स्ववासभवनाच्छिवराजधानीं सौन्दर्यराशिकमलानि विकाशयन्तीं देवीं भजे हृदि परामृतसिक्तगात्राम् आनन्दजन्मभवनं भवनं श्रुतीनां चैतन्यमात्रतनुमम्ब तवाश्रयामि ब्रह्मेश विष्णुभिरुपासितपादपद्मां सौभाग्यजन्मवसतिं त्रिपुरे यथावत् सर्वार्थभावि भुवनं सृजतीन्दुरूपा या तद्विभर्तिपुरनर्कतनुः स्वशक्त्या ब्रह्मात्मिका हरति तत्सकलं युगान्ते तां शारदां मनसि जातु न विस्मराम्युत् नारात्मिका हरति तत्सकलं युगान्ते तां शारदां मनसि जातु न विस्मराम्युत् नारायणीति नरकार्णवतारिणीति गौरीति खेदशमनीति सरस्वतीति ज्ञानप्रदेति नयनत्रयभूषितेति त्वामद्रिराजतनये विबुधा वदन्ति पदये स्तुवन्ति जगन्मातः श्लोकैर्द्वादशभिक्रमात् त्वामानुप्राप्य वा सिद्धि प्राप्नुयुस्ते परां गतिम् इति श्रीभैरवी तन्त्रभैरव भैरवी संवादे श्रीभैरवी स्तोत्रं सम्पूर्णं तम् श्रीभारवी कवचम् श्रीपार्वत्युवाच देवदेव महादेव सर्वशास्त्रविशारद कृपां कुरु जगन्नाथ धर्मज्ञोऽसि महामते भैरवीया पुरा प्रोक्ता विद्या त्रिपुरपूर्विका तस्यास्तु कवचं दिव्यं मह्यं कथय तत्त्वतः तस्यास्तु वचनं श्रुत्वा जगाद जगदीश्वरः अद्भुतं कवचं देव्या भैरव्या दिव्यरूपि वै ईश्वर उवाच कथयामि महाविद्या कवचं सर्वदुर्लभम् शृणुष्व त्वञ्च विधिना श्रुत्वा गोप्यन्तवापि तत् यस्या प्रसादात् सकलं बिभर्मि भुवनत्रयम् यस्या सर्वं समुत्पन्न यस्यामद्यापि तिष्ठति माता पिता जगद्धन्या जगद्ब्रह्मस्वरूपिणी
सिद्धिदात्री च सिद्धा स्याद सिद्धा दुष्टजन्तुषु सर्वभूतहितकरी सर्वभूतस्वरूपिणी ककारी पातु मां देवी कामिनी कामदायिनी एकारी पातु मां देवी मूलाधार स्वरूपिणी एकारी पातु मां देवी भूरि सर्वसुखप्रदा लकारी पातु मां देवी इन्द्राणी वरवल्लभा रिंकारी पातु मां देवी सर्वदा शंभु सुंदरी एतैर्वर्णैर्महामाया शंभवी पातु मस्तकम् ककारे पातु मां देवी शर्वाणी हरगेहिनी मकारे पातु मां देवी सर्वपापप्रणाशिनी ककारे पातु मां देवी कामरूपधरा सदा ककारे पातु मां देवी शंबरारि प्रिया सदा पकारी पातु मां देवी धराधरणि रूपधृक् रिंकारी पातु मां देवी आकारार्ध शरीरिणी एतैर्वर्णैर्महामाया कामराहु प्रियावतु मकार पातु मां देवी सावित्री सर्वदायिनी ककार पातु सर्वत्र कलांबर स्वरूपिणी चवदाह पातु मां देवी लक्ष्मी सर्वसुलक्षणा ह्रीं पातु मां तु सर्वत्र देवी त्रिभुवनेश्वरी एतैर्वर्णैर्महामाया पातु शक्तिस्वरूपिणी वाग्भवं मस्तकं पातु वदनं कामराजिका शक्तिस्वरूपिणी पातु हृदययन्त्रसिद्धिदा सुन्दरी सर्वदा पातु सुन्दरी परिरक्षति रक्तवर्णा सदा पातु सुन्दरी सर्वदायिनी नानालंकार संयुक्ता सुन्दरी पातु सर्वदा सर्वांग सुन्दरी पातु सर्वत्र शिवदायिनी जगदाह्लाद जननी शंभुरूपा च मां सदा सर्वमन्त्रं मयि पातु सर्वसौभाग्यदायिनी सर्वलक्ष्मीमयी देवी परमानन्ददायिनी सर्वदा देवी गानशङ्खनिधिः शिवा पातु पद्मनिधिर्देवी सर्वदा शिवदायिनी दक्षिणामूर्तिर्मां पातु ऋषिः सर्वत्र मस्तके पंक्तिश्छन्दस्वरूपा तु मुखे पातु सुरेश्वरी गन्धाष्टकात्मिका पातु हृदयं शङ्करी सदा सर्वसम्मोहिनी पातु पातु संक्षोभिणी सदा सर्वसिद्धिप्रदा पातु सर्वाकर्षणकारिणी शोभिनी सर्वदा पातु भशिनी सर्वदावतु महेश्वरी सदा पातु कौमारी सर्वदावतु सर्वाह्लादनकारी मां पातु सर्ववशंकरी क्षेमंकरी सदा पातु सर्वांग सुंदरी तथा सर्वांग युवती सर्वं सर्वसौभाग्यदायिनी वाग्देवी सर्वदा पातु वाणिनी सर्वदावतु वशिनी सर्वदा पातु महासिद्धिप्रदा सदा सर्वविद्राविणी पातु गणनाथः सदावतु दुर्गादेवी सदा पातु बटुकः सर्वदावतु क्षेत्रपालः सदा पातु पातु चावर्षान्तिका अनन्तः सर्वदा पातु वराह सर्वदावतु पृथिवी सर्वदा पातु स्वर्णसिंहासनं तथा रक्तामृतं च सततं पातु मां सर्वकालतः सुरानवः सदा पातु कल्पवृक्षः सदावतु श्वेतचक्रं सदा पातु रक्तदीपः सदावतु मन्दनोद्यानं सततं पातु मां सर्वसिद्धये दिक्पालाः सर्वदा पान्तु द्वन्द्वौघा सकलास्तथा वाहनानि सदा पान्तु अस्त्राणि पान्तु सर्वदा शस्त्राणि सर्वदा पान्तु योगिन्य पान्तु सर्वदा सिद्धाः पान्तु सदा देवी सर्वसिद्धिप्रदावतु सर्वांग सुंदरी देवी सर्वदावतु मां तथा आनंदरूपिणी देवी चित्स्वरूपा चिदात्मिका सर्वदा सुंदरी पातु सुंदरी भव सुंदरी
वृक्ष देवालये घोर संकटे दुर्गमे गिरौ अरण्ये प्रान्तरे वापि पातु मां सुन्दरी सदा इदं कवचमित्युक्तं मन्त्रधारश्च पार्वती यः पठेत् प्रयतो भूत्वा त्रिसन्ध्यं नियतः शुचि तस्य सर्वार्थ सिद्धिः साध्यमानसि वर्तते कोरोचन कुङ्कुमेन रक्तचन्दनकेन वा स्वयंभू कुसुमै शुक्लर्भूमिपुत्रे शनौ सुरे श्मशाने प्रान्तरे वापि शून्यागार शिवालये स्वशक्त्या कुरुणायन्त्रं पूजयित्वा कुमारिका तन्मनुं पूजयित्वा च गुरुपङ्क्तिं तथैव च वेद्यै बलिं निवेद्याथ नरमाचारसूकरै नकुलैर्महिषैर्मेषैः पूजयित्वा विधानतः कृत्वा सुवर्णमध्यस्थं कण्ठे वा दक्षिणे भुजे अभेदौ शुभनक्षत्रे सूर्यस्योदयने तथा नतः धृत्वा सुवर्णमध्यस्थं कण्ठे वा दक्षिणे भुजे सुतिथौ शुभनक्षत्रे सूर्यस्योदयने तथा नतः हरयित्वा च कवचं सर्वसिद्धिलभेन्नरः कवचस्य च माहात्म्यं नः वर्षशतैरपि हरयित्वा च कवचं सर्वसिद्धिलभेन्नरः कवचस्य च माहात्म्यं नः वर्षशतैरपि शक्नोमि तु महेशानि वक्तुं तस्य फलं तु यत् न दुर्भिक्षफलं तत्र न चापि पीडनं तथा सर्वविघ्नप्रशमनं सर्वव्याधिविनाशनम् कवचस्य च माहात्म्यं नाह वर्षशतैरपि शक्नोमि तु महेशानि वक्तुं तस्य फलं तु यत् न दुर्भिक्षफलं तत्र न चापि पीडनं तथा सर्वविघ्नप्रशमनं सर्वव्याधिविनाशनं सर्वरक्षाकरं चतुर्वर्गफलप्रदं यत्र पुत्र न वक्तव्यं न दातव्यदादाचनं च नोपपाप्य विधानेन पूजयत् सततं सुधि तत्रापि दुर्लभं मन्ये कवचं देवरूपिणं पुरो प्रसादमासाद्य विद्यां प्राप्य सुतोऽपि तत्रापि कवचं दिव्यं दुर्लभं भुवनत्रये श्लोकवास्तवमेकवाक्यः पठे प्रयतः शुचि तत्रापि दुर्लभं मन्ये कवचं देवरूपिणं पुरो प्रसादमासाद्य विद्यां प्राप्य सुतोऽपि तत्रापि कवचं दिव्यं दुर्लभं भुवनत्रये श्लोकवास्तवमेकवाक्यः पठे प्रयतः शुचि तस्य सर्वार्थसिद्धिः स्यात् शङ्करेण प्रभाषितं गुरुर्देवो हरः साक्षात् पत्नी तस्य च पार्वती अभेदेन यजन्यस्तु तस्य सिद्धिरदूरतः इति श्रीरुद्रयामुने भैरवी संवादे श्रीभैरवी कवचं सम्पूर्णम्। अगर आपको हमारा वीडियो पसंद आया हो तो कृपया चैनल को सब्सक्राइब करें और बेल आइकन दबाएं ताकि आपको हमारे नए वीडियो की नोटिफिकेशन सबसे पहले मिले। आपके लाइक और कमेंट्स हमें और बेहतर कंटेंट बनाने के लिए प्रेरित करते हैं, इसलिए हमें अपने विचार ज़रूर बताएं। धन्यवाद और जुड़े रहिए हमारे चैनल सनातन पल्स के साथ।